प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। प्रथमं साईनाथाय, द्वितीयं द्वारकामायिने, तृतीयं तीर्थराजाय, चतुर्थं भक्तवत्सले। पञ्चमं परमात्माय, षष्ठमं च शिर्डीवासिने, सप्तमं सद्गुरुनाथाय, अष्टमं अनाथनाथरे। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसञ्चं यः पठे नरः। नवमं निराडम्बराय, दशमं दत्तावतारिणे। एतानि दशनामानि त्रिसञ्चं यः पठे नरः, सर्वकष्टभयान्मुक्तो साईनाथ गुरुकृपः। ॐ शान्ति शान्ति शान्ति।